एका पाठशाला वर्तते सरस्वती वेदपाठशाला इति। बहुशः 2000 मध्ये इति मन्ये 2000 स्वामिपादाः सञ्चारक्रमेण तत्र ओरिस्सा प्रान्तम् आगतवन्तः। तदा तस्मिन् ग्रामे श्रीपादानाम् आगमनम् अभवत्। श्रीपादानां विशेष अनुग्रहेण श्री सुगुणेन्द्रतीर्थ वेदपाठशाला इति तत्र पाठशाला स्थापिता वर्तते। तत्र इदानीमपि 20 विद्यार्थिनः वेदपठनं करिष्यन्ति। भारतीयप्राचीनवैदिकशिक्षणमपि प्राप्नुवन्ति। तत्र तादृशसम्बन्धः लोकभाषाप्रचारसमितेः अनन्तरं परमपूज्य श्रीपादानां मध्ये वर्तते। अद्य लोकभाषाप्रचारसमितिपक्षतः विशेषसङ्घटनात्मकं कार्यक्रमम् अत्र आयोजितं वर्तते। अतः श्रीवादिराजसंशोधनप्रतिष्ठानद्वारा अनन्तरं लोकभाषाप्रचारसमितिपक्षतः परमपूज्यानां कृते श्री श्री सुगुणेन्द्रतीर्थ श्रीपादानां चरणसन्निधाने अनन्तप्रणतिपूर्वक स्वागतं व्याहरामि। परमपूज्य श्रीपादानां शिष्याः सदा आचार्ये निरताः अध्ययनशीलाः श्रीकृष्णस्य विशेष पूजारताः परमपूज्याः श्री श्री सुश्रीन्द्रतीर्थ श्रीपादाः अत्र विराजन्ते। तेषां परमानुग्रहेण विशेष कार्ययोजना सिद्धा वर्तते। तेषाम् अनुग्रहं सर्वदा वयं प्रार्थयामः। ते अत्र आगत्य अस्मान् अनुगृह्णन्तु इति सम्प्रार्थ्य तेषां कृते अनन्तप्रणतिपूर्वकं स्वागतं व्याहरामि। वेदिका मध्ये ज्येष्ठाः विद्वांसाः जयशंकर महाभागाः सन्ति। ते उत्तरभारते अत्यन्तप्रख्याताः भागवतकाराः। ते विशेषतः केवल अस्माकं स्वामिपादानां भावचित्रं वीडियो दृष्ट्वा एव ते उक्तवन्तः अहम् उडुपीम् आगमिष्यामि इति। ते अत्र रात्रौ एव आगताः सन्ति। तेषां कृते अहं स्वागतं व्याहरामि। अनन्तरं सर्वे लोकभाषाप्रचारसमितेः सदस्याः सन्ति। तेषां कृते अपि श्रीकृष्णमठस्य पक्षतः स्वागतं व्याहरामि। मञ्चे विराजन्ते विद्वान् हरिप्रसाद भट्ट महाभागाः। तेषां कृते अपि स्वागतं व्याहरामि। अत्र बहवः डॉक्टर राघवेन्द्र पै महाभागाः अनन्तरं डॉक्टर तिरुमल महाभागाः सर्वे अपि भवन्तः सर्वे आगतवन्तः। सर्वेषां कृते स्वागतं व्याहरामि। इदानीं श्री पुत्तिगे विद्यापीठस्य विद्यार्थिनः आगत्य वेदघोषां कुर्वन्तु इति प्रार्थयामि। एकदा एव उद्घाटनमपि स्वामिपादाः करिष्यन्ति। परमपूज्यानां तत्र अवसरः वर्तते श्रीकृष्णपूजायाः समयः। अतः वयम् इदानीम् उद्घाटनकार्यक्रमे भागं स्वीकुर्मः। वेदघोष। ओम श्री गुरुभ्यो नमः। हरि ओम। सत्यं प्रपद्ये ऋतं प्रपद्ये अमृतं प्रपद्ये प्रजापते प्रियान्तनुवमनार्तां प्रपद्ये इदमहं पञ्चदशेन वज्रेण निशन्तं भ्रातृव्यमवक्रामामि योऽस्मान् द्वेष्टि यञ्च वयं द्विष्मः भूर्भुवः सुवः हिं सत्यं दशा हरिः ओम्। लोकभाषा प्रचार समितेः राष्ट्राध्यक्षः डॉक्टर सदानंद दीक्षित महाभागाः अत्र आगत्य 5 निमेषाभ्यन्तरे प्रास्ताविकवचनं समर्पयतु इति प्रार्थयामि। समयः नास्ति, केवल 5 निमेषे एव।
असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ओम शांति शांति शांति। ओम परम पवित्रे रजत पुरे महाप्रभोः श्रीकृष्णस्य मूलसन्निधाने अत्र परमपावने सुप्रसिद्धे उडुपी क्षेत्रे तत्र पुनः अद्वितीय शास्त्र संन्यास परंपरायाः मूर्तिमन्तः वैदिक विचार परंपरायाः सन्यासी प्रवराः पूज्य स्वामी सुगुणेन्द्र तीर्थचरणाः तेषां अद्वितीय सन्यासी व्यक्तित्व संपन्नानां येषां प्रयासेन समग्र विश्वे विविधेषु राष्ट्रेषु मंदिराणां स्थापन पुरस्सरं न केवलं हिंदू धर्मस्य हिंदू संस्कारस्य अपरं च वैदिक परंपरायाः स्थापनायाः यद् अभूतपूर्वम् आंदोलनम् अधुना प्रचलदस्ति तादृशानाम् अद्वितीय सन्यासी परंपरा प्रतीकभूतानां श्रीपादानां भद्रके श्री सुगुणेन्द्र सरस्वती वेद संस्थान संस्थापकानां वेद संस्थान पक्षतः ओडिशा राज्ये वैदिक परंपरायाः समुद्घाटनार्थं क्रियमाणानां कार्यक्रमाणां संस्थापकानां अस्मद् गुरुवर्याणां सन्निधाने अद्य अत्र अस्माकं पर्याय श्री पुत्तिगे मठ पक्षतः श्री वादिराज शोध संस्थान से आनुकूल्येन लोकभाषा प्रचार समिति सहयोगेन क्रियमाणस्य अस्य विश्वगीता सम्मेलनस्य समुद्घाटन समारोहे अहं भवतां सर्वेषां स्वागत वचनाभिव्यक्ति पूर्वकं स्वामीपादानां चरणबंधन पूर्वकं पुनः पुनः हार्दिकम् अभिनंदनं स्वागतं धन्यवादं च विज्ञापयामि। विशेषतः अस्माकं परममिदं गौरवस्थानं यत्र न केवलम् अस्माकम् अधुना पर्याय पीठाधीश्वराणां पूज्य स्वामी सुगुणेन्द्र तीर्थचरणानां सान्निध्यं प्राप्तम् अपि तु अस्मिन् उद्घाटन समारोहे तेषां शिष्योत्तमानां श्री सुश्रीन्द्र तीर्थ सरस्वतीनामपि अत्र परमं पवित्रं सान्निध्यं प्राप्य वयं सर्वेपि कृतकृत्याः अहमपि तेषां संन्यास परंपरायाम् अत्यन्तं शास्त्रीय विद्वत्तमानां श्रीचरणानां स्वामीनां सुश्रीन्द्र तीर्थ श्रीपादानां कृते अपि प्रणाम पुरस्सरम् अस्य कार्यक्रमस्य साफल्यार्थं पुनः पुनः तत्र अहं तेषां प्रणामं करोमि। तेषां कृतेपि अहं तत्र तेषाम् आनुकूल्यम् अनुग्रहं च वयं प्रार्थयामहे इत्युक्त्वा अहं पुनः
तत्र तु डॉक्टर बिपिन बिहारी सतपथी महोदय लोकभाषा प्रचार समिति ते तु आदिपुरुषेषु अन्यतमाः ते अत्र समागताः ओडिशाराज्यस्य अध्यक्षाः सन्ति तेषां समीपे सन्ति किं नाम हरिप्रसाद महोदयः तेषामपि अहमत्र स्वागतं करोमि श्रीमन्तः डॉक्टर निरञ्जन साहू महोदय ते जयपुर वास्तव्यः राजस्थाने निवसन्ति अतः ते राजस्थान शाखा अध्यक्षाः सन्ति अत्र प्रोफेसर जयशंकर झा महोदयः ये तत्र दर्भङ्गायां द्वारभङ्गे मैथिल पाण्डित्यपरम्परायाः प्रतीकभूतः प्रोफेसर जयशंकर झा महोदय तेषामपि अहं स्वागतं करोमि अत्र राष्ट्रस्य विविधेभ्यः प्रान्तेभ्यः समागताः राजस्थानतः असमतः ओडिशातः तत्र पुनः अन्येभ्यः राज्येभ्यः समागताः भवन्तः सर्वेपि अत्र सन्ति अहं भवतां सर्वेषाम् अत्र स्वागतं कृत्वा विशेषतः कर्नाटकस्य बहुभ्यः स्थानेभ्यः समागतानां विदुषाम् अत्र स्वागतं करोमि तेनैव सह लोकभाषा प्रचार समितेः अपि यद् आसीदेक विशेषसङ्कल्पः यत् संस्कृतेन सह संस्कृतेः अपि भूयान् प्रचारः स्यात् समग्रे विश्वे तस्यैव कार्यक्रमस्य अद्य अयमारम्भः सञ्जातः अतः एनं कार्यक्रमं वयम् अग्रे नेतुमपि वयं बद्धः परिकरः भवामः पुनः पुनः महाप्रभो श्रीकृष्णस्य चरणतले तत्र प्रणामाञ्जलिं विज्ञाप्य कार्यक्रमस्य साफल्यनिमित्तं तत्र श्रीपादानां आशीषं कामये नमो नमः धन्यवादः ಪರಮ ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರ ಸನ್ನಿಧಾನದಲ್ಲಿ ನಡೆಯುವ ಈ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಅನೇಕ ಜನ ಈಗಾಗಲೇ ಆನ್ಲೈನ್ನಲ್ಲಿ ಭಾಗವಹಿಸಿ ತಮ್ಮ ಸಂದೇಶಗಳನ್ನು ಸಲ್ಲಿಸ್ತಾ ಇದ್ದಾರೆ. ದೇಶದ ಅನೇಕ ಭಾಗಗಳಿಂದ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗವಹಿಸುವುದಕ್ಕೆ ಮತ್ತು ನಿರಂತರ 12 ತಿಂಗಳ ಈ ಒಂದು ಯೋಜನೆಗೆ ಸುಮಾರು 372 ಜನ ತಮ್ಮ ಹೆಸರನ್ನು ನೋಂದಣಿ ಮಾಡಿದ್ದಾರೆ. ಅಂದರೆ ಭಗವದ್ಗೀತೆಯ ವಿವಿಧವಾದ ಅಧ್ಯಾಯಗಳಲ್ಲಿ ತಮ್ಮ ಪ್ರಬಂಧವನ್ನು ಮಂಡನೆ ಮಾಡುವುದಕ್ಕಾಗಿ ಅದೊಂದು ಸಂತಸದ ವಿಚಾರ ಅಂತ ಹೇಳ್ತಾ ಪರಮಪೂಜ್ಯ ಶ್ರೀಪಾದರ ಸಂಕಲ್ಪದಂತೆ ಶ್ರೀ ವಾದಿರಾಜ ಸಂಶೋಧನಾ ಪ್ರತಿಷ್ಠಾನ ಭಗವದ್ಗೀತೆಯ ಡಿಪ್ಲೊಮಾ ಕೋರ್ಸ್ ಬಹುಶಃ ಕರ್ನಾಟಕದಲ್ಲಿ ಮೊಟ್ಟ ಮೊದಲು ಆರಂಭ ಮಾಡಿದ ಸಂಸ್ಥೆ ನಮ್ಮದೇ. ಅದು ಭಗವದ್ಗೀತೆಯಲ್ಲಿ ಡಿಪ್ಲೊಮಾ ಕೋರ್ಸು ಅದು ಆರಂಭವಾಗಿ 2 ತಿಂಗಳಿಗೆ ಮಣಿಪಾಲ್ ಯೂನಿವರ್ಸಿಟಿಯಿಂದಲೂ ಕೂಡ ಈಗ ಭಗವದ್ಗೀತಾ ಡಿಪ್ಲೊಮಾ ಕೋರ್ಸು ಆರಂಭವಾಗಿದೆ. ಕರ್ನಾಟಕ ಸಂಸ್ಕೃತ ವಿಶ್ವವಿದ್ಯಾಲಯದ ಮಾನ್ಯತೆಯಲ್ಲಿ ಭಗವದ್ಗೀತಾ ಡಿಪ್ಲೊಮಾ ಕೋರ್ಸು ಪ್ರಾರಂಭವಾಗಿದೆ. ತುಂಬ ಸಂತೋಷ. ಅಂದರೆ ಆರಂಭದ ಹಂತದಲ್ಲಿ 135 ಜನ ನೋಂದಣಿಯನ್ನು ಮಾಡಿಕೊಂಡಿದ್ದಾರೆ. ಅಂತಹ ಒಂದು ಅಭಿಯಾನಗಳು ನಡೀತಾ ಇದೆ. ಪರಮ ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರು ಈ ಸಂದರ್ಭದಲ್ಲಿ ಅನುಗ್ರಹ ಸಂದೇಶವನ್ನು ನೀಡಿ ನಮ್ಮನ್ನು ಆಶೀರ್ವದಿಸಬೇಕಾಗಿ ಕೇಳಿಕೊಳ್ತಾ ಇದ್ದೀನಿ. ತದನಂತರದಲ್ಲಿ ಎಲ್ಲರಿಂದ ಪ್ರಬಂಧ ವಾಚನಗಳು ಪ್ರಾರಂಭವಾಗ್ತದೆ. ಆರಂಭದಲ್ಲಿ ಪರಮಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರಿಂದ ಅನುಗ್ರಹ ಸಂದೇಶ. ಪೂರ್ವೇಪಿ ಕರ್ದಮ ಪರಾಶರ ಪಾಂಡು ಮುಖ್ಯಾಃ ಯತ್ಸೇವೆಯಾ ಗುಣಗಣಾಢ್ಯಮಪತ್ಯಮಾಪುಃ ತಂ ಪೂರ್ಣ ಸದ್ಗುಣತನಂ ಕರುಣಾಮೃತಾಬ್ಧಿಂ ನಾರಾಯಣಂ ಕುಲಪತಿಂ ಶರಣಂ ರಜೇಮ. ನಿರ್ಮಥ್ಯ ಉಗ್ರಭವಾರ್ಣವೇ ನಿಜಮನೋಪೀಷ್ಟಂ ದಿಶಾಮೀತಿ ಯಃ ಸಮ್ಯಕ್ ಜ್ಞಾಪಯಿತುಂ ಕರೇಣ ವಿಲಸನ್ಮಂಥಾನಂ ಅನ್ಯೇನ ಚ ರಮ್ಯಂ ದಾಮದತನ್ಮಹೇಶರಜತಗ್ರಾಮಶ್ರಿಯೋಲಂಕೃತಿಃ ಕರ್ಮಂದೀಶ್ವರಭಕ್ತಿಬಂಧನವಶಃ ಪ್ರೀತೋಸ್ತು ಕೃಷ್ಣಪ್ರಭುಃ. ಪಾಪಾವಲಿ ಪಾಟನಪಟ್ವಪಾಂಗಃ ಶ್ರೀಪಾಣಿಪದ್ಮಾಂಚಿತಜಾನುಜಂಕಃ ಗೋಪಾಲಬಾಲಕೃಪಯಾ ಸ್ವಯನ್ನಃ ಶ್ರೀಪಾಂಡುರಂಗೋ ಭವತು ಪ್ರಸನ್ನಃ. ವ್ಯಾಸಾಯ ಭವನಾಶಾಯ ಶ್ರೀಶಾಯ ಗುಣರಾಶಯೇ ಹೃದ್ಯಾಯ ಶುದ್ಧವಿದ್ಯಾಯ ಮಧ್ವಾಯ ಚ ನಮೋ ನಮಃ. ಪ್ರಥಮೋ ಹನುಮನ್ನಾಮ ದ್ವಿತೀಯೋ ಭೀಮ ಏವ ಚ ಪೂರ್ಣಪ್ರಜ್ಞಃ ತೃತೀಯಸ್ತು ಭಗವತ್ಕಾರ್ಯಸಾಧಕಃ. ಬುದ್ಧಿರ್ಬಲಂ ಯಶೋಧೈರ್ಯಂ ನಿರ್ಭಯತ್ವಂ ಅರೋಗತ ಅಜಾಡ್ಯಂ ವಾಕ್ಪಟುತ್ವಂಚ ಹನುಮಸ್ಮರಣಾತ್ ಭವೇತ್. ಆಪಾದಮೌಲಿಪರ್ಯಂతం ಗುರುಣಾಂ ಆಕೃತಿಂ ಸ್ಮರೇತ್ ತೇನ ವಿಘ್ನಾಃ ಪ್ರಣಶ್ಯಂತಿ ಸಿದ್ಧ್ಯಂತಿ ಚ ಮನೋರಥಾಃ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಅಸ್ಮಾಕಂ ಚತುರ್ಥ ಪರ್ಯಾಯ ಪರ್ವಣಿ ಶ್ರೀಕೃಷ್ಣ ಸನ್ನಿಧೌ ಗೀತಾಚಾರ್ಯ ಸನ್ನಿಧೌ ವಿಶ್ವಗೀತಾ ಸಮ್ಮೇಳನಂ ಉದ್ಘಾಟಯಿತುಂ
महान् सन्तोषः सञ्जातः। उडुपी क्षेत्रं श्रीकृष्णस्य विशेषसन्निधानपात्रं तथा अप्रतिमं त्रिलोक्यां त्रिषु लोकेषु असदृशं क्षेत्रम्। अत्र हरिहरसमागमः वर्तते। उडुपी शब्दस्य अर्थः महादेवः, साक्षात् महारुद्रः। उडु नाम नक्षत्राणि। उडुपः नक्षत्रपतिः चन्द्रः। चन्द्रः अत्र तपः कृत्वा महादेवस्य अनुग्रहं प्राप्तवान्। अतः अत्र चन्द्रमौळीश्वरदेवस्थानं मूलदेवस्थानं देवालयः अत्र वर्तते। तस्मात् कारणात् अत्र उडुपि इति नामधेयं प्रसिद्धम् आसीत्। उडुपः अत्र अनुगृहीतः इति कारणात् उडुपि इति नामधेयं। चन्द्रमौळीश्वरस्थानम्। एवं चन्द्रमौळीश्वरसमीपे अनन्तेश्वरः वर्तते। तत्र साक्षात् परशुरामः वर्तते। नारायणः, बदरीनारायणः, परशुरामः, अनन्तपद्मनाभः इति नारायणसन्निधानं, विशेषसन्निधानं। साक्षात् परशुरामः अत्र आगत्य यज्ञे भागं प्राप्तवान्। अस्माभिः रामस्य यत् हविः समर्पणं क्रियते तस्य स्वीकारार्थं साक्षात् परशुरामः अत्र आगत्य अत्रैव सन्निहितः वर्तते। अतः हरिहरयोः समागमः उडुपिक्षेत्रे। तदनन्तरं जगद्गुरुश्रीमध्वाचार्याः अत्र श्रीकृष्णस्य प्रतिष्ठां कृतवन्तः। साक्षात् श्रीकृष्णभगवान् स्पर्शं कृत्वा यं विग्रहं रुक्मिण्यै अदात्, सः विग्रहः नौकाद्वारा उडुपीम् आगतः। मध्वाचार्य भक्त्या कृष्णः अत्र आगतः वर्तते। तादृश श्रीकृष्णस्य प्रतिष्ठां श्रीमध्वाचार्याः अत्र कृत्वा 800 वर्षात् पूर्वम् अष्टमठानां स्थापनं कृतवन्तः। अष्टमठस्वामिनः पर्यायक्रमेण प्रतिवर्षद्वयं कृष्णपूजा सौभाग्यं प्राप्नुवन्ति। तादृश कृष्णक्षेत्रमपि अत्र वर्तते। हरिहरौ श्रीकृष्णः, श्रीमध्वाचार्याः साक्षात् हनुमतः अवतारः, भीमसेनस्य अवतारः। एवं वायुसन्निधानं, महारुद्रस्य सन्निधानं, श्रीकृष्णस्य सन्निधानम् अप्रतिमं त्रिलोक्याम् इति। अत्रस्थमध्वसरोवरस्य साक्षात् गङ्गा आगता इति प्रतीतिः वर्तते। तादृशपवित्रक्षेत्रे, गीताचार्यस्य क्षेत्रे अतिपवित्रग्रन्थः भगवद्गीताविषये अत्र सम्मेलनं प्रारब्धम् इति महान् सन्तोषः सञ्जातः। अस्माकं 50 वर्ष सन्न्यासस्वीकारस्य वर्षः प्रारम्भः भवति। एतादृशसमये एव तत्र गीतासम्मेलनं समग्रविद्वद्भिः कारयितव्यम् इति अपेक्षा द्वारा देशतः बहुदूरतः अनेके विद्वांसः, अनेके विद्यार्थिनः आगताः, नेपालतः आगताः। तादृश सर्वविदुषां विद्यार्थिनाम् अपि अस्माभिः हार्दं स्वागतं व्याह्रियते। महान् सन्तोषः। श्रीमद्भगवद्गीताचार्यस्य सन्निधौ यदि गीतासम्मेलनं भवति, कृष्णः अत्यन्तं सन्तुष्टः भवति। कृष्णस्य अतिप्रियं वस्तु भगवद्गीता। स्वयमेव श्रीकृष्णः घोषितवान्, अध्येष्यते च यैमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः। यः यः मम गीतां पठति, प्रचारं करोति, अनुसरति,
तम् अहं मम आप्त इष्टभक्तः इति स्वीकरोमि इति स्वयं श्रीकृष्णः घोषितवान्। तादृशकृष्णसन्निधौ कृष्णस्य अत्यन्तप्रियभूता श्रीमद्भगवद्गीतायाः सम्मेलनं समर्पणम् इति महान् सन्तोषदायकः विचारः वर्तते। तादृशसम्मेलनं सूक्ष्मरूपेण इदानीं प्रारब्धं, पुनः अन्ताराष्ट्रीयभगवद्गीतासम्मेलनं बृहद्रूपेण कर्तव्यम् इति सिद्धता अपि क्रियमाणा वर्तते। तादृशसम्मेलनार्थं भवन्तः सर्वे अपि आगताः इति महान् सन्तोषः। अस्माकं सदानन्ददीक्षितमहोदयः सः संस्कृतसारथी वर्तते। लोकभाषाप्रचारस्य पार्थसारथी यथा वर्तते, एवं संस्कृतसारथी अस्माकं सदानन्ददीक्षितमहोदयः वर्तते। तादृशः सदानन्ददीक्षितमहोदयस्य नेतृत्वेन एतादृशसम्मेलनम् अस्माकं वादिराजसंशोधनसंस्थया अपि एतादृशसम्मेलनं प्रचलति। अस्माकं गोपालाचार्यद्वारा एतादृशसम्मेलनस्य सिद्धता क्रियमाणा कृता वर्तते। सन्तोषस्थानं वादिराजतीर्थानाम् आराधनापर्व अपि एतत् वर्तते। ह्यस्तने एव श्रीवादिराजस्वामिनाम् आराधनम्, अद्य उत्तराराधनं, तथा व्यासराजतीर्थमहोदयानामपि आराधनम्। अतः वादिराजतीर्थानां व्यासराजतीर्थानाम् आराधनासमये हरिहरक्षेत्रे श्रीकृष्णसन्निधौ गीताचार्यसन्निधौ एतादृशभगवद्गीतासम्मेलनं यत् क्रियमाणं वर्तते, तेन भगवान् श्रीकृष्णः सन्तुष्टः भवतु। सर्वेषां विदुषां सर्वेषां विद्यार्थिनां विशेष अनुग्रहं करोतु। पुनरपि लोके सर्वत्र संस्कृतवैभवं तत् पुनः आगच्छतु इति अस्माकं या अपेक्षा वर्तते सा परिपूर्णा भवतु इति आशास्य एतादृशसम्मेलनस्य चालनं कृत्वा वयं विरमामः। स्वामीपादाः इदानीमेव आगामि विराट् सम्मेलनस्य स्वरूपं घोषितवन्तः। अक्टोबर् 24, 25, 26 विश्वस्तरीयविद्वज्जनाः अत्र आगमिष्यन्ति। विराट् संस्कृतसम्मेलनं